सुमुखश्चैकदन्तश्च कपिलो गजकर्णिकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि आपटे शृणुयादपि पूजारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटश्चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये अभीप्सिद्धार्थ सिद्ध्यर्थं पूजितो यासुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरणे त्र्यम्बके गौरी नारायणि नमोस्तुते सर्वदा सर्वकार्येषु नास्ति सर्वमङ्गलम् येषां हृदयस्तु भगवान् मङ्गलाय तनो हरे देवलगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते गृहस्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजया येषामिन्देवरस्यामो हृदयस्थो जनार्दनः यत्र योगेश्वरा कृष्णो यत्र पार्थो धनुर्धरा तत्र सर्वजयो भूतिर्ध्रुवानि चिरमतिर्मम अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरे सर्वेष्वारम्भकारेषु त्रिभुवनेश्वरः देवादिसन्धुरासिद्धिं ब्रह्मेशान जनार्दनः विश्वे सम्माधवं गृह्णीं दण्डपाणिं च भैरवं वन्दे काशी गुहां गङ्गां भवानी मणिकर्णिकां वक्रतुण्डमहाकाय कोटिसूर्य समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा